यथातो विकृतिविज्ञानीयं शारीरं व्याख्यास्यामः इति हस्माहुरात्रेयादयो महर्षयः पुष्पं फलस्य धूमोऽग्नेर्वर्षस्य जलदोदयः यथा भविष्यतो लिङ्गं मृष्टं मृत्योस्तथा ध्रुवम् आयुष्मक्रियाः सर्वाः सफलाः सम्प्रयोजिताः भवन्ति भिषजां भूत्यै कृतज्ञ इव भूभुजी क्षीणायुषि कृतं कर्म व्यर्थं कृतमिवाधमे अयशो देहसन्देहं स्वार्थहानिं च यच्छति तर्हीदानीं गतासूनां लक्षणं सम्प्रचक्षते विकृकृतेः प्राज्ञैः प्रदिष्टारिष्टसंज्ञया अरिष्टन्नास्ति मरणं दृष्टरिष्टं च जीवितम् अरिष्टेरिष्टविज्ञानं न च रिष्टेऽप्यनैपुणात् केचित्तु तद्विधेत्याहुस्थाय्यस्थायि विभेदतः दोषाणामपि बाहुल्याद्गिष्टाभासः समुद्भवेत् शनशमेषाम्येत्स्थाय्यवश्यन्तु मृत्यवे रूपेन्द्रियस्वरच्छाया प्रतिच्छाया क्रियादिषु अन्येष्वपि च भावेषु प्राकृतेष्वनिमित्ततः विकृतिर्या समासेन रिष्टं तदिति लक्षयेत् केशरोमनिरभ्यङ्गं यस्याभ्यक्तमिवेक्ष्यते यस्यात्यर्थञ्चले नेत्रे स्तब्धान्तर्गतनिर्गते जिह्मे विस्तृतसंक्षिप्ते संक्षिप्तविनतभ्रूणि उद्भ्रान्तदर्शने हीनदर्शने नकुलोपमे कपोताभे अलाताभे श्रुते लुलितपक्ष्मणि नासिकात्यर्थविवृता संवृता पिटिकाचिता उच्छूना स्फुटिताम्लाना यस्य ओष्ठो यात्यधोधरः ऊर्ध्वन्द्वितीयस्यातां वा पक्वजम्बूनिभावुभौ सशर्कराश्यावास्ताम्राः पुष्पितपङ्किताः सहसैव पतेयुर्वा जिह्वा जिह्या विसर्पिणी चूनाशुष्का गुरुश्यावालिप्ता सुप्ता सकण्टका शिरः शिरोधरा वोढुं पृष्ठं वा भारमात्मनः हनू वा पिण्डामास्यस्थं शक्नुवन्ति न यस्य च यस्यानिमित्तमङ्गानि गुरूण्यतिलघूनि वा विषदोषाद्विना यस्य खेभ्यो रक्तं प्रवर्तते उत्सिक्तं मेहनं यस्य वृषणावति निःसृतौ अतोऽन्यथा वा यस्य स्यात् सर्वे ते कालचोदिताः यस्यापूर्वास्सिरालेखा बालेन्द्वाकृतयोऽपि वा ललाटे बस्तिशीर्षे वा षण्मासान्न स जीवति पद्मिनीपत्रवत्तोऽयं शरीरे यस्य देहिनः प्लवते प्लवमानस्य षण्मासास्तस्य जीवितम् हरिताभास्सिरा यस्य रोमकूपाश्च संवृताः सोम्लाभिलाषी पुरुषः पित्तान्मरणमश्नुते यस्य गोमयचूर्णाभण्णं मूर्ध्निमुखेऽपि वा सस्नेहं मूर्ध्निधूमो वा मासान्तं तस्य जीवितम् मूर्ध्रुवोर्वा कुर्वन्ति सीमन्तावर्तकानवाः मृत्युं स्वस्थस्य षड्रात्रात्रिरात्रादातुरस्य तु जिह्वाश्या वा मुखं पूतिसव्यमक्षि निमज्जति खगा वा मूर्ध्नि लीयन्ते यस्य तं परिवर्जयेत् यस्य स्नातानुलिप्तस्य पूर्वं शुष्यत्युरो भृशम् आर्द्रेषु सर्वगात्रेषु सोऽर्धमासन्न जीवति अकस्माद्युगपद्गात्रे वर्णौ प्राकृतवैकृतौ तथैवोपचयग्लानिरौक्ष्यस्नेहादिमृत्यवे यस्य स्फुटेयुरङ्गुल्यो नाकृष्टा न स जीवति क्षवकासादिषु तथा यस्यापूर्वोध्वनिर्भवेत् ह्रस्वो दीर्घोऽति वोच्छ्वासः पूतिः सुरभिरेव वा आप्लुतानाप्लुते काये यस्य गन्धोऽतिमानुषः मलवस्त्रव्रणादौ वा वर्षान्तं तस्य जीवितम् भजन्ते यङ्गसौरस्याद्यं यूकामक्षिकादयः त्यजन्ति वातिवैरस्यात् सोऽपि वर्षन्न जीवति सततोष्मसुगात्रेषु शैत्यं यस्योपलक्ष्यते शीतेषु भृशमौष्ण्यं वा स्वेदस्तम्भोऽप्यहेतुकः यो जातशीतपिटिकः शीताङ्गो वा विदह्यते उष्णद्वेषी च शीतार्तः सप्रेताधिपगोचरः उरस्यूष्मा भवेद्यस्य जठरे चातिशीतता भिन्नं पुरेशं तृष्णा च यथा प्रेतस्तथैव सः मूत्रं पुरेशं निष्ठूतं शुक्रं वाप्सु निमज्जति
निष्ठ्यूतं बहुवर्णं वा यस्य मासात् स नश्यति घनीभूतमिवाकाशमाकाशमिव योगनम् अमूर्तमिव मूर्तं च मूर्तञ्चामूर्तवत् स्थितम् तेजस्व्यतेजस्तद्वच्च शुक्लं कृष्णमसच्च सत् अनेत्ररोगश्चन्द्रं च बहुरूपमलाञ्छनम् जाग्रक्षांसि गन्धर्वान् प्रेतनन्याश्च तद्विधान् रूपं व्याकृति तत्तच्च यः पश्यति स नश्यति तर्षीणां समीपस्थां यो न पश्यत्यरुन्धतीम् ध्रुवमाकाशगङ्गां वास न पश्यति तां समाम् मेघतो योघनिर्घोषवीणापणववेणुजान् शृणोत्यन्याश्च यः शब्दा न सतोऽपि वा निष्पीड्यकर्णौ शृणुयान्न यो धुकधुकास्वनम् तद्वद्गन्धरसस्पर्शान् मन्यते यो विपर्ययात् सर्वशो वा न यो यश्च दीपगन्धन्न जिघ्रति विधिना यस्य दोषाय स्वास्थ्याय विधिना रसाः यः पांसुनेव कीर्णाङ्गो योऽङ्गे घातन्न वेत्ति वा अन्तरेण तपस्तीव्रं योगं वा विधिपूर्वकम् जानात्यतीन्द्रियं यश्च तेषां मरणमादिशेत् हीनो दीनस्वरो व्यक्तो यस्य स्याद्गद्गदोऽपि वा सहसा यो विमुह्योद्वा विवक्षुर्न स जीवति स्वरस्य दुर्बलीभावं हानिं च बलवर्णयोः रोगवृद्धिमयुक्त्या च दृष्ट्वा मरणमादिशेत् अपस्वरं भाषमाणं प्राप्तं मरणमात्मनः श्रोतारं चास्य शब्दस्य दूरतः परिवर्जयेत् संस्थानेन प्रमाणेन वर्णेन प्रभयापि वा छाया विवर्तते यस्य स्वप्नेऽपि प्रेत एव सः आतपादर्शतो यादौ या संस्थानप्रमाणतः छायागात्सम्भवत्युक्ता प्रतिच्छायेति सा पुनः वर्णप्रभाश्रया यातु सा छायैव शरीरगा भवेद्यस्य प्रतिच्छाया छिन्ना भिन्नाधिकाकुला विशिराद्विशिरा जिह्वा विकृता यदि वान्यथा तं समाप्तायुषं विद्यान्न चेल्लक्ष्यनिमित्तजा प्रतिच्छायामयी यस्य न चाक्ष्णीक्ष्येत कन्यका खादीनां पञ्चपञ्चानां छाया विविधलक्षणाः नाभसी निर्मला नीला सस्नेहा सप्रभेव च वाताद्रजोरुणाश्या वा भस्मरूक्षा हतप्रभा विशुद्धरक्ता त्वाग्नेयी दीप्ताभा दर्शनप्रिया शुद्धवैदूर्यविमला सुस्निग्धा तोयजा सुखा स्थिरा घना शुद्धा श्यामा श्वेता च पार्थिवी वायवी रोगमरणक्लेशायान्याः सुखोदयाः प्रभोक्ता तैजसी सर्वा सा तु सप्तविधा स्मृता रक्ता पीतासिताश्या वा हरिता पाण्डुरासिता यास्युर्विकासिन्यस्निग्धाश्च विमलाश्च याः ताः शुभामलिनारूक्षाः संक्षिप्ताश्चाशुभोदयाः वर्णमाक्रामति छाया प्रभावर्णप्रकाशिनी आसन्ने लक्ष्यते छाया विकृष्टे भाप्रकाशते नाच्छायो नाप्रभः कश्चिद्विशेषाश्चिह्नयन्ति तु शुभाशुभोत्पत्तिं काले छाया समाश्रयाः निकषन्निव यः पादौ च्युतांसः परिसर्पति हीयते बलतः शश्वद्योन्नमश्नन् हितं बहु योल्पाशी बहुविण्मूत्रो बह्वाशी चाल्पमूत्रविट् पाशीकफेनार्तो दीर्घं श्वसिति चेष्टते दीर्घमुच्छ्वस्य योऽस्वन्निश्वस्य परिताम्यति ह्रस्वं यः प्रश्वसिति व्याविद्धं स्पन्दते भृशम् शिरो विक्षिपते कृच्छ्राद्योञ्चयित्वा प्रपाणिकौ यो ललाटात् श्रुतस्वेदश्लथसन्धानबन्धनः उत्थाप्यमानः सम्मुह्येद्यो बली दुर्बलोऽपि वा उत्तान एव स्वपिति यः पादौ विकरोति च शयनासनकुड्यादेर्यो सदेव जिगर्क्षति आहास्यहासी सम्मुह्यन् यो लेढिदशनच्छदौ उत्तरौष्ठं परिलिहन् फूत्कारांश्च करोति यः यमभिद्रवतिच्छाया कृष्णापीतारुणापि वा भिषग्भेषजपानान्न गुरुमित्रद्विषश्च ये वशगाः सर्व एवैते विज्ञेयाः समवर्तिनः ग्रीवाललाटहृदयं यस्य स्विद्यति शीतलम्
उष्णोपरः प्रदेशश्च शरणं तस्य देवताः पूर्वरूपाणि सर्वाणि ज्वरादिष्वतिमात्रया यं विशन्ति विशत्येनं मृत्युर्ज्वरपुरःसरः योऽणुज्योतिरनेकाग्रो दुःच्छायो दुर्मनः सदा बलिबलिभृतो यस्य प्रणीतन्नोपभुञ्जते निर्निमित्तं च यो मेधां शोभामुपचयं श्रियम् प्राप्यतो वा विभ्रंशं स प्राप्नोति यमक्षयम् गुणदोषमयी यस्य स्वस्थस्य व्याधितस्य वा यात्यन्यथा त्वं प्रकृतिः पण्मासान्न स जीवति भक्तिशीलं स्मृतिस्त्यागो बुद्धिर्बलमहेतुकम् षडेतानि निवर्तन्ते षड्भिर्मासैर्मरिष्यतः मत्तवद्गतिवाक्कम्पमोहामासान्मरिष्यतः नश्यत्यजानन् षडहात्केशलुञ्चनवेदनाम् न याति यस्य चाहारः कण्ठं कण्ठामयादृते प्रेष्याः प्रतीपतां यान्ति प्रेताकृतिरुदीर्यते यस्य निद्रा भवेन्नित्या नैव वा न स जीवति त्रमापूर्यते श्रूणां स्विद्यतश्वरणौ भृशम् चक्षुश्चाकुलतां याति यमराज्यं गमिष्यतः यैः पुरा रमते भावैररतिस्तैर्न जीवति सहसा जायति यस्य विकारः सर्वलक्षणः निवर्तते वा सहसा सहसा स विनश्यति ज्वरो निहन्ति बलवान् गम्भीरो दैर्घरात्रिकः सप्रलापभ्रमश्वासः क्षीणं शूनं हतानलम् अक्षामं सक्तवचनं रक्ताक्षं हृदि शूलिनम् सशुष्ककासः पूर्वाहेयोपराह्णेऽपि वा भवेत् बलमांसविहीनस्य श्लेष्मकाससमन्वितः रक्तपित्तं भृशं रक्तं कृष्णमिन्द्रधनुष्प्रभम् ताम्रहारिद्रहरितं रूपं रक्तं प्रदर्शयेत् रोमकूपप्रविसृतं कण्ठास्य हृदये सजत् वाससोरञ्जनं पूतिवेगवच्चातिभूरि च वृद्धं पाण्डुज्वरच्चर्दिकासशोफातिसारिणम् कासश्वासौ ज्वरच्छर्दितृष्णातिसारशोभिनम् यक्ष्मापार्श्वरुजानाः रक्तच्छर्द्यं सतापिनम् छर्दिर्वेगवती मूत्रशकृद्गन्धिः सचन्द्रिका सास्रविट्पूयरुक्कासश्वासवत्यनुषङ्गिणी तृष्णान्यारोगक्षपितं बहिर्जिह्वं विचेतनम् मदात्ययोतिशीतार्तं क्षीणं तैलप्रभाननम् अर्शांसि पाणिपन्नाभिगुदमुष्कास्य शोभिनम् हृत्पार्श्वाङ्गरुजाच्छर्दिपायुपाकज्वरातुरम् अतीसारो यकृत्पिण्डमांसधावनमेचकैः तुल्यस्तैलघृतक्षीरदधिमज्जवसासवैः मस्तुलुङ्गमशीपूयवेसवाराम्बुमाक्षिकैः अतिरक्तासितस्निग्धपूत्यच्छघनवेदनः कर्बुरः प्रस्रवन् धातून्निष्पुरेषोऽथवातिविट् मक्षिकाक्रान्तो राजीमांश्चन्द्रकैर्युतः शीर्णपायुवलिं मुक्तनालं पर्वास्थिशूलिनम् स्रस्तपायुम्बलक्षीणमन्नमेवोपवेशयन् सतृक्ष्वासज्वरच्चर्दिदाहानाः प्रवाहिकः अश्मरीशूनवृषणं बद्धमूत्रं रूजार्दितम् मेहस्तृड्दाहपिटिकामांसकोथातिसारिणम् पिटिकामर्महृत्पृष्ठस्तनांसगुदमूर्धगाः पर्वपादकरस्था वा मन्दोत्साहं प्रमेहिणम् सर्वं च मांससङ्कोथदाहतृष्णामदज्वरैः विसर्पमर्मसंरोधहिद्माश्वासभ्रमक्लमैः गुल्मः पृथुपरेणाहो घनः कूर्म इवोन्नतः शिरानद्धोज्वरच्छर्दिहिद्माध्मानरुजान्वितः कासपीनसहृल्लासश्वासातीसारशोफवान् विण्मूत्रसङ्ग्रहश्वासशोफहिद्माज्वरभ्रमैः मूर्च्छाच्चर्द्यति सारैश्च जठरं हन्ति दुर्बलम् शूनाक्षं कुटिलोपस्थमुपक्लिन्नतनुत्वचम् विरेचनहृतानाहमानह्यन्तं पुनः पुनः पाण्डुरोगश्वयथुमान् पीताक्षिनखदर्शनम् तन्द्रादाहारुचिच्छर्दिमूर्च्छाध्मानातिसारवान् अनेकोपद्रवयुतः पादाभ्यां प्रसृतो नरम्
नारीं शोभो मुखाद्धन्ति कुक्षिगुह्यादुभावपि राजीचितस्रवं छर्दिज्वरश्वासातिसारिणम् ज्वरातिसारौषोपान्तेष्वयथुर्वातयोक्षये दुर्बलस्य विशेषेण जायन्तेऽन्ताय देहिनः श्वयथुर्यस्य पादस्थः परिस्रस्ते च पिण्डिके सीदतः सक्थिनी चैव तं भिषक् परिवर्जयेत् आननं हस्तपादं च विशेषाद्यस्य शुष्यतः शूयेते वा विना देहात्समासाद्यातिपञ्चताम् विसर्पः कासवैवर्ण्यज्वरमूर्च्छाङ्गभङ्गवान् भ्रमास्य शोफहृल्लासदेहसादातिसारवान् कुष्ठं विशीर्यमाणाङ्गं रक्तनेत्रं हतस्वरम् मन्दाग्निं जन्तुभिर्जुष्टं हन्ति तृष्णातिसारिणम् वायुः सुप्तत्वचं भुग्नं कम्पशोफरुजातुरम् वातास्रं मोहमूर्च्छायमदास्वप्नज्वरान्वितम् शिरोग्रहारुचिश्वाससङ्कोचस्फोटकोऽथवत् शिरोरोगारुचिश्वासमोहविड्भेदतृड्भ्रमैः घ्नन्ति सर्वामयाः क्षीणस्वरधातुबलानलम् वातव्याधिरपस्मारी कुष्ठीरक्त्युदरीक्षयी गुल्मी मेहि च तां क्षीणान् विकारेऽल्पेऽपि वर्जयेत् बलमांसक्षयस्तीव्रो रोगवृद्धिररोचकः यस्य तुरस्य लक्ष्यन्ते त्रीन् पक्षन्न स जीवति वाताष्ठीलातिसमृद्धा तिष्ठन्ती दारुणा हृदि तृष्णयानुपरीतस्य सद्यो मुष्णाति जीवितम् पिण्डिके वायुर्नीत्वा नासाञ्च जिह्मताम् क्षीणात्यायम्यमन्ये वा सद्यो मुष्णाति जीवितम् नाभीगुदान्तरं गत्वा वङ्क्ष्णौ वा समाश्रयन् गृहीत्वा पायुहृदये क्षीणदेहस्य वा बली मलान् बस्तिशिरो नाभिं विबध्य जनयन् रुजम् कुर्वन् वक्ष्णयोः तृणां भिन्नपुरीशताम् श्वासं जनयन् वायुर्गृहीत्वा गुदवङ्क्ष्णम् वितत्य परशुकाग्राणि गृहीत्वोरश्च मारुतः तिमितस्यातताक्षस्य सद्यो मुष्णाति जीवितम् सहसा ज्वरसन्तापश्नामूर्च्छाबलक्षयः विश्लेषणं च सन्धीनां मुमूर्षोरुपजायते गोसर्गे वदनाद्यस्य स्वेदः प्रच्यवते भृशम् लेपज्वरोपतप्तस्य दुर्लभन्तस्य जीवितम् प्रवालगुलिकाभासा यस्य गात्रे मसूरिकाः उत्पद्याशु विनश्यन्ति न चिरात् स विनश्यति मसूरविदलप्रख्यास्तथा विद्रुमसन्निभाः अन्तर्वक्राः किणाभाश्च विस्फोटा देहनाशनाः कामलाक्ष्णोर्मुखं पूर्णं शङ्खयोर्मुक्तमांसता सन्त्रासश्चोष्णताङ्गे च यस्य तं परिवर्जयेत् अकस्मादनुधावच्च विघृष्टं त्वक्समाश्रयम् चन्दनो क्षीरमदिराकुणपध्वाङ्क्षगन्धयः शैवालकुक्कुटशिखाकुङ्कुमालमषीप्रभाः अन्तर्दाहानिरोष्माणः प्राणनाशकराव्रणाः यो वातजो न शूलायमर्मजश्चरुजेनयः अचूर्णश्चूर्णकीर्णाभो यत्राकस्माच्च दृश्यते शक्तिध्वजादीनां सर्वांस्तान् वर्जयेद्रणान् विण्मूत्रमारुतवहं कृमिणं च भगन्दरम् घट्टयन् जानुना जानुपादा उद्यम्य पातयन् योपास्यति मुहुर्वक्रमातुरो न स जीवति दन्तैश्छिन्दन्नखाग्राणितैश्च केशांस्तृणानि च भूमिं काष्ठेन विलिखन् लोष्टं लोष्टेन ताडयन् हृष्टरोमा सान्द्रमूत्रः शुष्ककासीज्वरी च यः मुहुर्हसन् मुहुक्ष्वेडन् शय्यां पादेन हन्ति यः मुहुश्छिद्राणि विसृशन्नातुरो न स जीवति मृत्यवे सहसार्तस्य तिलकव्यङ्गविप्लवः मुखे दन्तनखे पुष्पञ्जठरे विविधाः सिराः ऊर्ध्वश्वासङ्गतोष्माणं शूलोपहतवङ्क्षणम् शर्म चानधिगच्छन्तं बुद्धिमान् परिवर्जयेत् विकारा यस्य वर्धन्ते प्रकृतिः परिहीयते सहसा सहसा तस्य मृत्युर्हरति जीवितम् यमुदरदिश्यातुरं वैद्यः सम्पादयितुमौषधम्
यतमानो न शक्नोति दुर्लभं तस्य जीवितम् विज्ञातं बहुशः सिद्धं विधिवच्चावचारितम् न सिद्ध्यत्यौषधं यस्य नास्ति तस्य चिकित्सितम् भवेद्यस्यौषधेन्नेवा कल्प्यमाने विपर्ययः कस्माद्वर्णगन्धादे स्वस्थोऽपि न स जीवति निवाते सेन्धनं यस्य ज्योतिश्चाप्युपशाम्यति आतुरस्य गृहे यस्य भिद्यन्ते वा पतन्ति वा अतिमात्रममत्राणि दुर्लभं तस्य जीवितम् यन्नरं सहसा रोगो दुर्बलं परिमुञ्चति संशयप्राप्तमात्रे यो जीवितं तस्य मन्यते कथयेन्न च पृष्टोऽपि दुःश्रवं मरणं भिषक् गतासोर्बन्धुमित्राणां न चेच्चेत्तं चिकित्सितुम् यमदूतपिशाचाद्यै यत्परासुरुपास्यते घ्नद्भिरौषधवीर्याणि तस्मात्तं परिवर्जयेत् आयुर्वेदफलं कृत्स्नं यदायुर्ज्ञे प्रतिष्ठितम् रिष्टज्ञानादृतस्तस्मात् सर्वदैव भवेद्भिषक् मरणं प्राणिनां दृष्टमायुः पुण्यो भक्षयात् तयोरप्यक्षयाद्दृष्टं विषमापरिहारिणाम् इति श्रीवैद्यपतिसिंहगुप्तसूनुः श्रीमद्वाग्भाटविरचितायामष्टाङ्गहृदयसंहितायां द्वितीये शारीरस्थाने विकृतिविज्ञानीयो नाम 5मोऽध्यायः।